अथ कनकधारास्तोत्रम्। वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अहं दानन्दसन्दोह बन्धुरं सिन्धुराननम्। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनाय। बाह्वान्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्या पतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाय। विश्वामरेन्द्रपदबिभ्रमदान्ददक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि एषन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय। इष्टाविशिष्टमतयोऽपि यया दयाद्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते। दृष्टिपृहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृशिष्ट मम पुष्करविष्टिराय। दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विशर्णे। दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाह। गिर्देवतेति गरुडध्वजसुन्दरेति शाखम्बरेति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै। नमोऽस्तु देवादिदयापरायै नमोऽस्तु शारङ्गायुधवल्लभायै। नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरुसंस्थितायै। नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै। नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै। नमोऽस्तु देवादिभिरर्चितायै। नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि। त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्ये। यत्कटाक्षमुपासनविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसै त्वां मुरारे हृदयेश्वरी भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद मह्यम्। दिग्गस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्तुलाङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया। स्तुन्वन्ति ते स्तुतिभिरमूभिरवन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरतरा भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाया। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनाया। भावान्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्या पतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। विश्वामरेन्द्रपदबिभ्रमदान्ददक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि एषन्निषेधतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। इष्टाविशिष्टमतयोऽपि यया दयाद्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते। दृष्टिपृहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृशिष्ट मम पुष्करविष्टिराया। दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विशर्णे। दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाह। गिर्देवतेति गरुडध्वजसुन्दरेति शाखम्बरेति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्यै नमोऽस्तु शतपत्रनिकेतनायै। पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शारङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरुसंस्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्ये यत्कटाक्षमुपासनविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसै त्वां मुरारे हृदयेश्वरी भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद मह्यम्। दिग्घस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्तुलाङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया। स्तुन्वन्ति ते स्तुतिभिरमूभिरवन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरतरा भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाया। अङ्गं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनिनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनाया। बाह्वान्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्या पतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। विश्वामरीन्द्रपदबिभ्रमदान्ददक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषेदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। इष्टाविशिष्टमतयोऽपि यया दयाद्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते। दृष्टिपृहष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृशिष्ट मम पुष्करविष्टिराया। दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशो विशर्णे। दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाह। गिर्देवतेति गरुडध्वजसुन्दरेति शाकम्बरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै। नमोऽस्तु देवादिदयापरायै नमोऽस्तु शारङ्गायुधवल्लभायै। नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरुसंस्थितायै। नमोऽस्तु लक्ष्मीकमलालयायै नमोऽस्तु दामोदरवल्लभायै। नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै। नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि। त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्ये। यत्कटाक्षमुपासनविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसै त्वां मुरारे हृदयेश्वरी भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद मह्यम्। दिग्घस्तिवे कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्तुलाङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयाया। स्तुन्वन्ति ते स्तुतिभिरमूभिरवन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरतरा भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाया। सुवर्णधारास्तोत्रं यञ्छङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं सकुबेरसमो भवेत्। इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः। क्रतौ कनकधारास्तोत्रं सम्पूर्णम्। अष्टलक्ष्मीः स्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि परिपालय माम्। ऐकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणासितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्षिणि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि परिपालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदातिसमावृतपरिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजितसेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मीरूपेण परिपालय माम्। अयि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधिलोकहितैषिणि स्वरसप्तविभूषितगाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलाशिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदितमर्चितकुङ्कुमधूसर भूषितवासिनि वाद्यनुते कनकधरास्तुतिवैभववन्दित शङ्करदेशिकमान्यप्रदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि परिपालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी परिपालय माम्। धिमि धिम धिं धिमि धिं धिमि धिं धिमि दुन्दुबिनादसुपूर्णमये धुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मीरूपेण पालय माम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि परिपालय माम्। ऐकलिकल्मषनाशिनि कामिनि। वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणासितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्षिणि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि परिपालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुरगपदातिसमावृतपरिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजितसेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मीरूपेण परिपालय माम्। अयि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषितगाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलाशिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदितमर्चितकुङ्कुमधूसर भूषितवासिनि वाद्यनुते कनकधरास्तुतिवैभववन्दित शङ्करदेशिकमान्यप्रदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि परिपालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी परिपालय माम्। धिमि धिम धिं धिमि धिं धिमि धिं धिमि दुन्दुबिनादसुपूर्णमये धुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मीरूपेण पालय माम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि परिपालय माम्। अयि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणासितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्षिणि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि परिपालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये। रथगजतुरगपदातिशमावृतपरिजनमण्डितलोकनुते। हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते। जय जय हे मधुसूदन कामिनि गजलक्ष्मीरूपेण परिपालय माम्। अयि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये। गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषितगाननुते। सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते। जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलाशिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये। अनुदितमर्चितकुङ्कुमधूसर भूषितवासिनि वाद्यनुते। कनकधरास्तुतिवैभववन्दित शङ्करदेशिकमान्यप्रदे। जय जय हे मधुसूदन कामिनि विजयलक्ष्मि परिपालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये। मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे। नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते। जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी परिपालय माम्। धिमि धिम धिं धिमि धिं धिमि धिं धिमि दुन्दुबिनाद सुपूर्णमये। धुम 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 शङ्खनिनाद सुवाद्यनुते। वेद पुराणेतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते। जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम्। सुमनसवन्दित सुन्दरि माधवि चन्द्रसहोदरि हेममये। मुनिगणवन्दित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते। जय जय हे मधुसूदन कामिनि आदिलक्ष्मि परिपालय माम्। अयि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये। क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणासितपादयुते। जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्षिणि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये। सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि परिपालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये। रथगजतुरगपदातिशमावृतपरिजनमण्डितलोकनुते। हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते। जय जय हे मधुसूदन कामिनि। गजलक्ष्मीरूपेण परिपालय माम्। अयि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तविभूषितगाननुते। सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलाशिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदितमर्चितकुङ्कुमधूसर भूषितवासिनि वाद्यनुते। कनकधरास्तुतिवैभववन्दित शङ्करदेशिकमान्यप्रदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि परिपालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे। नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी परिपालय माम्। धिमि धिम धिं धिमि धिं धिमि धिं धिमि दुन्दुबिनाद सुपूर्णमये धुम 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 शङ्खनिनाद सुवाद्यनुते। वेदपुराणेतिहाससुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मीरूपेण पालय माम्। अष्टलक्ष्मी नमस्तुभ्यं वरदे कामरूपिणी विष्णुवक्षस्थलारूढे भक्तमोक्षप्रदायिनी शङ्खचक्रगदाहस्ते विश्वरूपिणि ते जयः। जगन्मात्रे च मोहिन्यै मङ्गलं शुभमङ्गलम्।